नारायण सूक्तम। ओम सहस्रकीरितं देवं विश्वाक्षं विश्वशंभुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वदपरमान् नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पदं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याताध्यानं नारायणः परः यच्च किञ्चिज्जगत्सर्वं दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविकं समुद्रेन्द्रं विश्वशम्भुवं पद्मकोशप्रतीकाशुभं हृदयं चाप्यधोमुखम् अधो निष्ठापितस्यान्देनाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महद् सन्तरकं शिलाविस्तुलम्बस्यापोषसन्निभम् तस्यान्ते सुशिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः सोग्रभोग्विभजन् तिष्ठन्नाहारमजरः कविः तिर्यगोर्ध्वमदशाही रश्मयस्तस्य सन्ततः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्ताद्विद्युल्लेखेव भास्वरा नीवारशुकवत्तन्वीतीतामास्तस्यणुपमा तस्याशिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्मश्च शिवः स हरिस्सेन्द्रस्योऽक्षरः परमस्वराड् ऋदगं सत्यं वरं ब्रह्म पुरुषं कृष्णपिङ्गलम् ओर्ध्वरेदं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् विष्णोर्नुकं वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागं श्रियो अस्कभायदुत्तरगं सदस्तं विचक्रमाण प्रेतोरुगायो विष्णोरराटमसि विष्णो ओ पृष्टमसि विष्णो स्न्यप्रेष्टो विष्णो स्यूरसि विष्णो ओ ध्रुवमसि वैष्णवमसि विष्णवे त्वा ओ शान्ति शान्ति शान्ति।